श्रीमत् शंकर भगवत्पाद विरचितं मद् भगवद्गीता भाष्यम् अथ षोडशोऽध्यायः। दैवी आसुरी राक्षसी इति प्राणिनां प्रकृतयः नवमे अध्याये सूचिताः। तासां विस्तरेण प्रदर्शनाय अभयं सत्त्वसंशुद्धिः इत्यादिः अध्यायः आरभ्यते। तत्र संसारमोक्षाय दैवी प्रकृतिः, निबन्धाय आसुरी राक्षसी च इति दैव्याः आदानाय प्रदर्शनं क्रियते, इतरयोः परिवर्जनाय च। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगस्व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। अभयम् अभिरुता। सत्त्वसंशुद्धिः सत्त्वस्य अंतःकरणस्य संशुद्धिः, संव्यवहारेषु परवञ्चनामाय अनृतादि परिवर्जनम्, शुद्धसत्त्वभावेन व्यवहारः इति अर्थः। ज्ञानयोगव्यवस्थितिः ज्ञानं शास्त्रतः आचार्यतः च आत्मादिपदार्थानाम् अवगमः, अवगतानाम् इन्द्रियादि उपसंहारेण एकाग्रतया स्वात्मसंवेद्यतापादनं योगः। तयोः ज्ञानयोगयोः व्यावस्थितिः व्यवस्थानं तन्निष्ठता। एषा प्रधाना दैवी सात्विकी संपत्। यत्र येषाम् अधिकृतानां या प्रकृतिः संभवति सात्विकी सा उच्यते। दानं यथाशक्तिः संविभागः अन्नादीनाम्, दमश्च बाह्यकरणानाम् उपशमः, अन्तःकरणस्य उपशमं शान्तिं वक्ष्यति। यज्ञश्च श्रौतः अग्निहोत्रादिः, स्मार्तश्च देवयज्ञादिः, स्वाध्यायः ऋग्वेदादि अध्ययनम् अदृष्टार्थम्, तपः वक्ष्यमाणं शारीरादि, आर्जवं ऋजुत्वं सर्वदा। किंच अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम्, दया भूतेष्वलोलुप्त्वम्, मार्दवम् रीरचापलम्। अहिंसा अहिंसनं प्राणिनां पीडावर्जनम्, सत्यम् अप्रियानृतवर्जितम् यथा भूतार्थवचनम्, अक्रोधः परैः आकृष्टस्य अभिहतस्य वा प्राप्तस्य क्रोधस्य उपशमनम्, त्यागः सन्न्यासः पूर्वं दानस्य उक्तत्वात्, शान्तिः अन्तःकरणस्य उपशमः, अपैशुनम् अपिशुनता, परस्मै पररन्ध्रप्रकटीकरणम् पैशुनम्, तद् अभावः अपैशुनम्, दया कृपा भूतेषु दुःखितेषु, अलोलुप्त्वम् इन्द्रियाणां विषयसन्निधौ अविक्रियः, मार्दवम् मृदुता अक्रौर्यम्, रीः लज्जा, अचापलम् असति प्रयोजने वाक्पाडिपादादीनाम् अव्यापारयितृत्वम्। किंच तेजक्षमाधृतिः शौचम् अद्रोहो नातिमानिता, भवन्ति सम्पदं दैवीम् अभिजातस्य भारत। तेजः प्रागल्भ्यं न त्वग्गता दीप्तिः, क्षमा आकृष्टस्य ताडितस्य वा अन्तर्विक्रियानुत्पत्तिः, उत्पन्नायां विक्रियायाम् उपशमनम् अक्रोधः इति अवोचाम। इत्थं क्षमायाः अक्रोधस्य च विशेषः। धृतिः देहेन्द्रियेषु अवसादं प्राप्तेषु तस्य प्रतिषेधकः अंतःकरण वृत्ति विशेषः।
येन उत्तम्बितानि करणानि देहश्च न अवसीदन्ति। शौचं द्विविधं मृज्जलकृतं बाह्यम् आभ्यन्तरं च मनोबुद्ध्योः नैर्मल्यं मायारागादिकालुष्य अभावः। एवं द्विविधं शौचम्। अद्रोहः परिजिघांसाभावः अहिंसनम्। नातिमानिता अत्यर्थं मानः अतिमानः। सः यस्य विद्यते सः अतिमानी। तद्भावः अतिमानिता तद् अभावः न अतिमानिता। आत्मनः पूज्यताशय भावनाभाव इत्यर्थः। भवन्ति अभयादीनि एतदन्तानि सम्पदम् अभिजातस्य। किं विशिष्टां सम्पदम्? दैवीं देवानां या सम्पत् ताम् अभिलक्ष्य जातस्य देवविभूत्यहर्यस भाविकल्याणस्य इत्यर्थः। हे भारत, अथ इदानीम् आसुरी सम्पत् उच्यते। दम्भो दर्पोऽतिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदम् आसुरीम्। दम्भः धर्मध्वजत्वम्। दर्पः विद्याधन स्वजनादिनिमित्तः उत्सेकः। अतिमानः पूर्वोक्तः। क्रोधश्च पारुष्यम् एव च परुषवचनम्। यथा काणं चक्षुष्मान्, विरूपं रूपवान्, हीनाभिजनम् उत्तमाभिजनः इत्यादि। अज्ञानं च अविवेकज्ञानं, कर्तव्य अकर्तव्यादि विषय मिथ्या प्रत्ययः। अभिजातस्य पार्थ। किम् अभिजातस्य इति आह। सम्पदम् आसुरीम् असुराणां सम्पत्। आसुरी ताम् अभिजातस्य इति अर्थः। अनयोः सम्पदोः कार्यम् उच्यते। दैवी सम्पद्विमोक्षाय निबन्धायासुरी मता। मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव। दैवी सम्पत् या सा विमोक्षाय संसारबन्धनात्। निबन्धाय नियतः बन्धः निबन्धः। तदर्थम् आसुरी सम्पत् मता अभिप्रेता तथा राक्षसी च। तत्र एवम् उक्ते सति अर्जुनस्य अन्तर्गतं भावं किम् अहम् आसुरसम्पद्युक्तः किं वा दैवसम्पद्युक्तः इति एवम् आलोचनारूपम् आलक्ष्य आह भगवान् मा शुचः शोकं मा कार्षीः। सम्पदं दैवीम् अभिजातः असि अभिलक्ष्य जातः असि। भाविकल्याणः त्वम् असि इत्यर्थः। हे पाण्डव, द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च। दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु। द्वौ द्विसंख्याकौ भूतसर्गौ भूतानां मनुष्याणां सर्गौ सृष्टि भूतसर्गौ सृज्येत इति सर्गौ भूतानि एव सृज्यमानानि दैवासुरसम्पद्वययुक्तानि इति द्वौ भूतसर्गौ इति उच्यते। द्वयाः वै प्राजापत्या देवाश्चासुराश्च इति श्रुतेः। लोके अस्मिन् संसारे इत्यर्थः। सर्वेषां द्वैविध्योपपत्तेः। कौ तौ भूतसर्गौ इति उच्यते। प्रकृतावेव दैव आसुर एव च। उक्तयोरेव पुनः अनुवादे प्रयोजनम् आह। दैवः भूतसर्गः अभयं सत्त्वसंशुद्धिः इत्यादिना विस्तरशः विस्तरप्रकारैः प्रोक्तः कथितः, न तु आसुरः विस्तरशः। अतः तत्परिवर्जनार्थम् आसुरं पार्थ मे मम वचनात् उच्यमानं विस्तरशः शृणु अवधारय।
आ अध्याय परिसमाप्तेः आसुरी सम्पत् प्राणिविशेषणत्वेन प्रदर्श्यते, प्रत्यक्षीकरणेन च शक्यते तस्याः परिवर्जनं कर्तुमिति। प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः, न शौचं नापि चाचारो न सत्यं तेषु विद्यते। प्रवृत्तिं च प्रवर्तनं यस्मिन् पुरुषार्थसाधने कर्तव्ये प्रवृत्तिः ताम्, निवृत्तिं च एतद्विपरीतां यस्मात् अनर्थहेतोः निवर्तितव्यं सा निवृत्तिः तां च। जनाः आसुराः न विदुः, न जानन्ति। न केवलं प्रवृत्तिनिवृत्ति एव ते न विदुः, न शौचं न अपि च आचारः न सत्यं तेषु विद्यते। अशौचाः अनाचाराः मायाविनः अनृतवादिनो हि आसुराः। किंच असत्यम् अप्रतिष्ठं ते जगद् आहुरनीश्वरम्, अपरस्परभुसम्भूतं किमन्यत् कामहैतुकम्। असत्यं यथा वयम् अनृतप्रायाः तथा इदं जगत् सर्वम् असत्यम्। अप्रतिष्ठं च न अस्य धर्माधर्मौ प्रतिष्ठा, अतः अप्रतिष्ठं च इति ते आसुराः जनाः जगत् आहुः। अनीश्वरं न च धर्माधर्म सव्यपेक्षकः, अस्य शासिता ईश्वरः विद्यते इति, अतः अनीश्वरं जगत् आहुः। किंच अपरस्परसम्भूतं कामप्रयुक्तयोः स्त्रीपुरुषयोः अन्योन्यसंयोगात् जगत् सर्वं सम्भूतम्। किम् अन्यत् कामहैतुकं कामहेतुकम् एव कामहैतुकम्। किम् अन्यत् जगतः कारणं, न किंचित् अदृष्टं धर्माधर्मादिकारणान्तरं विद्यते जगतः, काम एव प्राणिनां कारणम् इति लोकायतिकदृष्टिः इयम्। एतां दृष्टिम् अवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। एतां दृष्टिम् अवष्टभ्य आश्रित्य नष्टात्मानः नष्टस्वभावाः विभ्रष्टपरलोकसाधनाः अल्पबुद्धयः, विषयविषया अल्प एव बुद्धिः येषां ते अल्पबुद्धयः, प्रभवन्ति उद्भवन्ति उग्रकर्माणः क्रूरकर्माणः हिंसात्मकाः, क्षयाय जगतः प्रभवन्ति इति सम्बन्धः। जगतः अहिताः शत्रवः इति अर्थः। ते च कामम् आश्रित्य दुष्पूरं दम्भमानमदान्विताः, मोहाद् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते अशुचिव्रताः। कामम् इच्छाविशेषम् आश्रित्य अवष्टभ्य दुष्पूरम् अशक्यपूर्णं दम्भमानमदान्विताः, दम्भश्च मानश्च मदश्च दम्भमानमदाः तैः अन्विताः दम्भमानमदान्विताः। मोहात् अविवेकतः गृहीत्वा उपादाय असद्ग्राहान् अशुभनिश्चयान् प्रवर्तन्ते लोके अशुचिव्रताः, अशुचीनि व्रतानि येषां ते अशुचिव्रताः। किंच चिन्ताम् अपरिमेयां च प्रलयान्ताम् उपाश्रिताः, कामोपभोगपरमा एतावद् इति निश्चिताः। चिन्ताम् अपरिमेयां च न परिमातुं शक्यते यस्याः चिन्तायाः यत्ता सा अपरिमेया। ताम् अपरिमेयां प्रलयान्तां मरणान्ताम् उपाश्रिताः सदा चिन्तापराः इति अर्थः। काम उपभोगपरमाः काम्यन्ते इति कामाः विषयाः शब्दादयः तद् उपभोगपरमाः। अयमेव परमः पुरुषार्थः यः कामोपभोगः इत्येवं निश्चितात्मानः एतावत् इति निश्चिताः।
आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान्। आशापाशशतैः, आशा एव पाशाः, तच्छतैः बद्धाः नियन्त्रिताः सन्तः सर्वतः आकृष्यमाणाः कामक्रोधपरायणाः कामक्रोधौ परम् अयनम् आश्रयः येषां ते कामक्रोधपरायणाः। ईहन्ते चेष्टन्ते कामभोगार्थं कामभोगप्रयोजनाय न धर्मार्थम् अन्यायेन परस्व अपहरणादिना इत्यर्थः। किम् अर्थसञ्चयान् अर्थप्रचयान्। ईदृशश्च तेषाम् अभिप्रायः। इदम् अद्य मया लब्धम् इदम् प्राप्स्ये मनोरथम् इदम् अस्तीदमपि मे भविष्यति पुनर्धनम्। इदम् द्रव्यम् अद्य इदानीम् मया लब्धम् इदञ्च अन्यत् प्राप्स्ये मनोरथम् मनस्तुष्टिकरम्। इदञ्च अस्ति इदमपि मे भविष्यति आगामिनि संवत्सरे पुनः धनं तेन अहं धनी विख्यातः भविष्यामि इति। असौ मया हतः शत्रुर्हनिष्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी। असौ देवदत्तनामा मया हतः दुर्जयः शत्रुः हनिष्ये च अपरान् अन्यान् वराकान् अपि। किम् एते करिष्यन्ति तपस्विनः सर्वथापि नास्ति मत्तुल्यः। कथम् ईश्वरः अहं भोगी सर्वप्रकारेण च सिद्धः अहं सम्पन्नः पुत्रैः नप्तृभिः न केवलं मानुषः बलवान् सुखी च अहमेव अन्ये तु भूमिभारायात् वितीर्णाः। आढ्यो विजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इत्याज्ञानं विमोहिताः। आढ्यः धनेन अभिजनवान् सप्तपुरुषं श्रोत्रियत्वादिसम्पन्नः तेन अपि न मम तुल्यः अस्ति कश्चित्। कः अन्यः अस्ति सदृशः तुल्यः मया। किंच यक्षे यागेन अपि अन्यान् अभिभविष्यामि दास्यामि नटादिभ्यः मोदिष्ये हर्षञ्च अतिशयं प्राप्स्यामि इति। एवम् अज्ञानविमोहिताः अज्ञानेन विमोहिताः विविधम् अविवेकभावम् आपन्नाः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्तु पतन्ति नरकेषु च। अनेकचित्तविभ्रान्ताः उक्तप्रकारैः अनेकैः चित्तैः विविधं भ्रान्ताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः। मोहः अविवेकः अज्ञानं तदेव जालम् इव आवरणात्मकत्वात् तेन समावृताः। प्रसक्ताः कामभोगेषु तत्र एव निषण्णाः सन्तः तेन उपचित कल्मषाः पतन्ति नरके अशुचौ वैतरण्यादौ। सर्वस्या आसुर्याः सम्पदः संक्षेपः अयम् उच्यते। यस्मिन् त्रिविधे सर्वः आसुरीसम्पद्भेदः अनन्तः अपि अन्तर्भवति। यत्परिहारेण परिहृतश्च भवति यत् मूलं सर्वस्य अनर्थस्य तत् एतत् उच्यते। त्रिविधं नरकस्येदं द्वारं नाशनम् आत्मनः कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत्। त्रिविधं त्रिप्रकारं नरकस्य प्राप्तौ इदं द्वारं नाशनम् आत्मनः। यद्द्वारं प्रविशन् एव नश्यति आत्मा कस्मैचित् पुरुषार्थाय योग्यो न भवति इति एतत्। अतः उच्यते द्वारं नाशनम् आत्मनः इति। किं तत्? कामः क्रोधः तथा लोभः
तस्मात् एतत्त्रयं त्यजेत्। यतः एतद्द्वारं नाशनम् आत्मनः तस्मात् कामादित्रयम् एतत् त्यजेत्। त्यागस्तुतिरि एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्ततो याति परां गतिम्। एतैः विमुक्तः कौन्तेय तमोद्वारैः तमसः नरकस्य दुःखमोहात्मकस्य द्वाराणि कामादयः तैः एतैः त्रिभिः विमुक्तः नरः आचरति अन्तिष्ठति। किम्? आत्मनः श्रेयः। यत् प्रतिबद्धः पूर्वं न आचचार तत् अपगमात् आचरति, ततः तदाचरणात् याति परां गतिः। यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम्। यः शास्त्रविधिं शास्त्रं वेदः तस्य विधिं कर्तव्य अकर्तव्य ज्ञानकारणं विधि प्रतिषेधाख्यम् उत्सृज्य त्यक्त्वा वर्तते कामकारतः कामप्रयुक्तः सन् न सः सिद्धिं पुरुषार्थयोग्यताम् अवाप्नोति न अपि अस्मिन् लोके सुखं न अपि परां प्रकृष्टां गतिं स्वर्गं मोक्षं वा। तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहार्हसि। इति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। तस्मात् शास्त्रं प्रमाणं ज्ञानसाधनं ते तव कार्य अकार्य व्यवस्थितौ कर्तव्य अकर्तव्य व्यवस्थायाम्। अतः ज्ञात्वा बुद्ध्वा शास्त्र विधानोक्तं विधि विधानं शास्त्रमेव विधानं शास्त्र विधानं कुर्यात् न कुर्यात् इत्येवं लक्षणं तेन उक्तं स्वकर्म यत् तत् कर्तुम् इह अर्हसि। इह इति कर्म अधिकार भूमि प्रदर्शनार्थम् इति। इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतौ कृतौ श्रीमद्भगवद्गीताभाष्ये षोडशोऽध्यायः।